यज्ञामायजन्ता यजन्ता यज्ञामायजन्ता यज्ञामायजन्ता यजन्ता यज्ञामायजन्ता देवा देवा आयजन्ता यज्ञामायजन्ता देवाः आयजन्ता देवा देवा आयजन्ता यजन्ता देवास्तानि तानि देवा आयजन्ता यजन्ता देवास्तानि देवास्तानि तानि देवा देवास्तानि धर्माणि धर्माणि तानि देवा देवास्तानि धर्माणि तानि धर्माणि धर्माणि तानि तानि धर्माणि प्रथमानि प्रथमानि धर्माणि तानि तानि धर्माणि प्रथमानि धर्माणि प्रथमानि प्रथमानि धर्माणि धर्माणि प्रथमान्यासन्नासन् प्रथमानि धर्माणि धर्माणि प्रथमान्यासन्ना प्रथमान्यासन्नासन् प्रथमानि प्रथमान्यासन्ना आसन्नित्यासन्ना तेह हते तेह नाकन्नाकगुं हते तेह नाकम्मा हनाकन्नाकगुं हनाकं महिमानो महिमानो नाकगुं हनाकं महिमानः नाकं महिमानो महिमानो नाकन्नाकं महिमानः सचन्त सचन्त महिमानो नाकन्नाकं महिमानः सचन्त महिमानः सचन्त सचन्त महिमानो महिमानः सचन्त जतरा जतरा सचन्त महिमानो महिमानः सचन्त सचन्त जतरा जतरा सचन्त सचन्त जतरा पूर्वे पूर्वे जतरा सचन्त सचन्त जतरा पूर्वे जतरा पूर्वे पूर्वे जतरा जतरा पूर्वे साध्याः साध्याः पूर्वे जतरा जतरा पूर्वे साध्याः पूर्वे साध्याः साध्याः पूर्वे पूर्वे साध्याः सन्ति सन्ति साध्याः पूर्वे पूर्वे साध्याः सन्ति साध्याः सन्ति सन्ति साध्याः साध्याः सन्ति देवा देवाः सन्ति साध्याः साध्याः सन्ति देवाः सन्ति देवा देवाः सन्ति सन्ति देवाः देवा इति देवाः हरिः ॐ।